பூமாதேவி அன்பர்கள் அனைவருக்கும் வணக்கம் இந்த நாளும் இனி வரப்போகும் நாட்களும் அனைவருக்கும் இனிமையானதாக அமைய வாழ்த்துக்கள் ஓம் நமோ பகவதே வாசுதேவாயா நாம் இன்று ஸ்ரீமத் பகவத்கீதையின் பதினைந்தாவது அதிகாரமான புருஷோத்தம யோகத்தை பாராயணம் செய்யப்போகிறோம் போகிறோம் ஏகாதசி அன்று இதனை பாராயணம் செய்வது மிகுந்த புண்ணியமும் மன அமைதியும் அனுகிரகமும் தரும் என்று சாஸ்திரங்கள் கூறுகின்றது இப்போது பகவானின் தியான ஸ்லோகங்களோடு தொடங்கி முழு பதினைந்தாம் அதிகாரத்தையும் ஒன்றாக பாராயணம் செய்வோம் பார்த்தாய பிரதிபோதிதாம் பகவதா நாராயணஸ்வயம் व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीमष्टादशाध्यायिनीम् अम्ब त्वामनुसन्धदामि भगवद्गीते नमोस्तुते नमोऽस्तु ते व्यासविशालबुद्धे पुल्लारविन्दाय दपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयप्रदीपः प्रपन्न तोत्रवेत्रैकपानये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः सर्वोपनिषदो गावो दोग्धा गोपालनन्दनः पार्थो वत्सुधीर्भोक्ता दुग्धं गीतामृतम् अहत् वसुदेवसुधं देवं कंसचानूरमर्दनम् देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम् भीष्मद्रोणतटा जयद्रतजला गान्धारणीलोत्पला शल्यग्राहवती कृपेण वह्नि कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदीकैवर्तघ केशवः पारासर्यवच सरोजममलं गीता त गन्धोद्घटं नानाख्यानकेसरं हरिकथा सम्बोधनाबोधितम् लोके सञ्जनषट्पदैदहरः पेपीयमानं मुदा भूयाद्भारतपङ्कजं कलिमलप्रध्वंसि न श्रेयसे मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्रूपातमहं वन्दे परमानन्दमाधवम् यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुण्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोनिषदैर्गायन्ति यं सामगाः ध्यानावस्ति तदग्गदेन मनसा पश्यन्ति यं योगिनो यश्या तं न विदुःक्सुरासुरगणाः देवाय तस्मै नमः अथ पञ्चदशोऽध्यायः श्रीभगवानुवाच ऊर्ध्वा मूलम् अतक्सागम् अश्वत्थं राहुरव्ययं छन्दांसि यस्य पर्णानि अधश्चोर्ध्वं प्रस्तुतास्तस्य साघाः गुणप्रवृद्धा विषयप्रवालाः अधस्य मूलान्यनुसन्दतानि कर्मानुबन्धिनि मनुष्यलोके न रूपमस्येह ततोपलभ्यते नान्तो न ना सम्प्रतिष्ठा अश्वत्तमेनं सुविरूढमूलम् असङ्गत्रेण दृढेन चित्वा ततत्पदं तत्परिमार्गितव्यं यस्मिन् गता न निवतन्ति भूयाः तमेव साध्यं पुरुषं प्रपद्ये यतक् प्रवृत्तिक्प्रसृता पुराणी निर्माणमोहाजितसङ्गदोषा

ममैवंसो जीवलोके जीवपूतस्सनातनः मनक्षैष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यद्वाप्नोति यच्छाभ्युत्क्रामतीश्वरः गृही द्वैतानि संयाति वायुर्गन्धानि वासयात् श्रोत्रं सक्षु स्पशनं च रसनं ग्राणमेव च अधिष्ठाय मनश्चायं विषयानु उपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषा यतन्तो योगिनश्चैनम् पश्यन्त्य आत्मन्यवस्थितं यदन्तोऽव्यकृतात्मानो नैनं पश्यन्त यचेतसः यदा द्वित्य तेजो जगद्बायसतेखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् गामाविश्य च भूतानि पुष्णामि चौषधी सर्वाः सोमो भूत्वा रसात्मकाः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तात् पचाम्यन्नं चतुर्विधम् सर्वस्य चाघं हृदि सन्निविष्टो मत्तत्स्मृतिर्ध्यान अपोहनं च वेदै च अहमेव वेद्यो वेदान्तकृत्वेदविदेव चाहम् द्वाविमौ पुरुषौ लोके शरक्षाक्षर एव च सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मे यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यस्मात् अक्षरम् अधिदोऽहम् अक्षरादविचोत्तमः अतोऽस्मि लोके वेदे च प्रतितत्पुरुषोत्तमः यो मामेव एव मसम्मूढो जानाति पुरुषोत्तमम् स सर्वविद्भजति मां सर्वभावेन भारता इति गुह्यतमं शास्त्रं मिदमुक्तं मया नगा एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च च भारता इति पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः இவ்வாறு நாங்கள் பகவத்கீதையின் பதினைந்தாவது அதிகாரமான புருஷோத்தம யோகம் பாராயணம் செய்தோம் இந்த அதிகாரத்தை ஏகாதசி அன்று பாராயணம் செய்தால் அது முழு கீதையை ஓதிய புண்ணியத்தை அளிக்கும் என்று புராணங்கள் கூறுகின்றன பகவான் கிருஷ்ணனின் அருள் எப்போதும் நம்மோடு நிலைத்திருக்கட்டும் ஓம்